Namaste. Moving ahead with the shloka recitation that is important from examination purpose or it could be clinical purpose. Kalpasthana, last six chapters, part of Virechana Kalpa. As usual, the level one is necessary for all the students. Level two will be for clinical purpose or examination after the level one. Whereas level three in this particular section is specifically meant for the entrance examinations where deeper questions may be asked mm -hmm. from. जुअलूर सर्वाद एको म्लादिभिरष्टौ च दश द्वौ सैन्धवादिभिः मूत्रेष्टादशयष्ट्यां द्वौ जीवकादौ चतुर्दश क्षीरादौ सप्तलेहेष्टौ चत्वारसितयापि च पानकादिषु पञ्चैव पञ्चमोदक चत्वारश्च घृते क्षीरे द्वौ चूर्णे तर्पणे तथा द्वौ मध्ये काञ्जिके द्वौ च दशान्ये षाढवादिषु श्यामाया स्त्रिवृतायाश्च कल्पेऽस्मिन् शतं दशोत्तरं सिद्धं योगानां परमर्षिणा चतुरङ्गुलकल्प शम्पाकश्चतुरङ्गुल प्रग्रह कृत्वमालश्च कर्णिकारोऽवघातक इण्डिकेशन् ज्वररुद्रोगवातासृक् उदावर्तादिरोगिषु राजवृक्षोदिकम्पत्यो मृदुर्मधुरशीतल बाले वृद्धे क्षते क्षीणे सुकुमारे च मानवे योज्यो मृद्वनुपायित्वा विशेषाच्चतुरङ्गुलि कल्पं दट् इस् टोटल् आफ् द्राक्षारसे सुरासीद्वो ीरसे सौवीरके कषाये च त्रिवृतो बिल्वकस्य च लेहेरिष्ठे घृते द्वे च योगा द्वादश नेक्स्ट् मोइ गैड् वित् कल्प तिल्वकस्तु तिल्व मतो लोध्रो बृहत्पत्रस्थिरीटक कल्प पञ्चदध्यादिबेस्तेकसुरासौवीरकेण च एकोरिष्टस्तथा योग एककम्पिल्लकेन च लेहास्त्रयोघ्रतेनापि चत्वारसंप्रकीर्तित योगास्तेलोद्रमूलानाम् कल्पेशोडश दर्शित नेक्स्ट जेनरेशन टू सुधा कल्प अध्याय नंबर टेन सना सुधा सुध पत्रक इंडिकेशन पांडुरुगोदरे गुलमे कुष्ठे दूषी विषादी श्वत मधुमेच दोषविभ्रान्तचेतसि कल्प विंशति सौवीरकादिभि सप्त सर्पिषाचरसेन च पानकं घ्रेय च योगायुषादिविस्त्रय द्वौ शुष्कमत्स्यमांसाभ्यां सुरैक च सर्पिषी महावृक्षस्य योगास्ते विंशति समुदावृत so सो सप्तला शंकिनी सप्तला चर्म साह्वा च बहुफेन सा। तिक्तला चैव यवतिक्ताक्षी इंडिकेशन ते गुल्मगररुद्रोगुष्टोदरादिषु विकासी तीक्ष्णरुक्षत्वात् योज्ये श्लेष्माधिकेषु तु नेक्स्ट् कल्प त्रिंशदुक्तं नवादिका तर्टि नैन् कषाय दश षट् चैव षट् ते च सर्पिषि पञ्चमध्ये पंचमध्यत्रयूलेह योगकंपिल्लकीतता सप्तलाशंकिनीव्यामते त्रिमषदुक्तनवाधिकः सो दिस इज रिलेटेड टू द सिक्स कल्प ऑफ वेरचना एंड आई मीन द फाइव कल्पना द लास्ट वन ईयर इज दंतितरवंती 11th एंड 12th चैप्टर यू नीड टू रिमेंबर हैविंग टू ड्रग्स ईच वन इज सप्तलाशंकिनी इन केस ऑफ 11 इन केस ऑफ

This you can learn only for the purpose of AIPGT and other entrance related. Otherwise, you can just skip this. Next, after the end of the individual kalpa, there are few pharmacological principles in relation to the shodhana and in general. Mentioned at the end of 12th chapter. We will be going through some of those important points. Veerudha Veeryam pradana Pradhananam Abhadakam विरुद्धवीर्यमप्येषाम् अधिकं अधिकम् तुल्यवीर्यैः क्रियासामर्थ्यमिष्यते अल्पस्यापि महार्थत्वम् प्रभूतस्याल्पकर्मताम् कुर्यात्संयोगविश्लेष कालसंस्कारयुक्तिभिः अपक्वं वमनं दोषं पच्यमानं विरेचनं निर्हरेद्वमनस्यथ पाकं न प्रतिपालयेत् दुर्बलं शोधितं पूर्वम् अल्पदोषं च मानवम् अपरिज्ञातकोष्ठं च पाययितौषधं मृदु नातिस्निग्धशरीराय दध्यात्स्नेहविरेचनं स्नेहोत्क्लिष्टशरीराय रुक्षं दद्याद्विरेचनम् खरोभ्यङ्गे स्मृतपाको मृदुर्नस्तक्रियासु च मध्यपाकं तु पानार्थे वस्तौ च विनियोजयेत् so with this we end the entire kalpasthana in two parts so in the coming days we'll be seeing the other chapters and other uh, sthana including the subject wise important shloka so if you like the content kindly like share and subscribe to the channel kindly don't forget to press the notification bell because whenever you get uh, whenever we upload a video you'll get a notification so that you don't miss any video until next time thank you